हरि ओम। श्री सत्य साईश्वरो देवधर्म संरक्षणोद्भवः अखिलेश्वरो अखिलाधार अद्भुतोद्भुतवृत्तवान् अष्टसिद्धिप्रदो देवः आत्मानन्दप्रदायकः आर्तिहरो आदिशक्ति अग्रगण्यो धुरन्धरः आत्मरूपो अजेयात्मा विश्ववन्द्या जगद्गुरुः आर्तत्राणो अचिन्त्यात्मा विश्वात्मा देवपुङ्गवः आद्यन्तरहितो साई आशापाशविनाशकः अचञ्चलो ज्योतिरूपा अच्युतो अनुरूपवान् अप्रमेयो अदृश्यात्या अतुलोद्भुतविग्रहः अमरो अमराधीशः भेदानन्दप्रदायकः अमृतो अमृताकाररविन्दाक्षो अरिन्दमः अव्यक्तो व्यक्तसाईशः आर्तरक्षणतत्परः आत्मतत्त्वोपदेशकः साक्षादाश्रितवत्सलः आदिदेवो सर्वशक्तः भक्तरक्षणतत्परः आनन्दभरितो साई आपद्बन्धुर्दयानिधिः इन्द्रभोगप्रदो देवः यक्षगन्धर्वसेवितः इतिभीतिहरो देवः ईशानो ईप्सितार्थतः ईश्वरो इष्टदो शम्भो ईशनत्रयवर्जितः ईश्वराम्बासुतो साई इष्टेष्टा वरदायकः उरगादिप्रियो देवः कालकर्ता कलाप्रियः उपदेष्टा परमोदारा उदारचरितोत्तमः उद्दामो उपमातीतः ऊर्जितो ऊर्जपालकः ओङ्काररूपो साईशा ओङ्कारप्रियशङ्करः ओङ्कारनिलयो देवः ओङ्कारस्तुतवैभवः ऋणत्रयहरो देवः ऋषिदेवगणैस्तुतः ऋजुमार्गो ऋजुकरः ऋजुमार्गोपदेशकः एकान्तप्रियो देवः शान्तिसाधनतत्परः ऐश्वर्यसिद्धिदो देवा औदार्यगुणसंयुतः कर्मयोगी कर्मकुशल कलिकल्मषनाशक कलानिधिः कलाधारो कलितापहरो हरः कवीनां कविसाईशः केशवो करुणाकरः कामरूपो कामहरः कालदर्पहरो शिवः कुबेरो धनाध्यक्षः कामक्रोधविनाशकः कृपानिधि कोमलाङ्गः कालातीतो महेश्वरः कालभैरवो स्रष्टा त्रिकूटस्थो कृपानिधिः कृतघ्नो पापविध्वंसी गोकर्णेशो महेश्वरः कोमलो कोमलाकारः कोटिसूर्यसमप्रभः कैलासपतिर्देवः ताण्डवप्रियशङ्करः गम्भीरो गगनान्तस्थः गङ्गाधरगिरिर्धरः गुणातीतो गुणनिधिः षड्गुण्यपरिपूरकः गीतामृतप्रदो देवः गोविन्दः गुणसम्भवः गायत्री जपसंसेव्यः जपज्ञानोपदेशकः गोपालो गोपतिर्जेता गीर्वाणगणपूजितः चतुष्षष्टिकलाकारो चतुर्वेदैस्तुतप्रभुः चैतन्यो सच्चिदानन्दः चतुरो चातुर्यदायकः चारुशीलो चारुरूपः चारुचन्द्रकलाधर चन्द्रविभो चारुकरुणः चारुवृत्तसमन्वितः चित्रावती तीरवासो जटाधारी महेश्वरः चित्तभ्रमहरो देवः प्रशान्तिनिलयेश्वरः जगन्मयो जगन्नाथः जगन्मोहनाकारक जयप्रदो जाड्यहरा जनजन्मनिबर्हणः
जगदीशो सृष्टिकरः जनजागृतिदायकः जरामरणवर्जितो देवः जगत्पतिजितेन्द्रियः जीवाधारो जीवरूपः जनाश्रय जनार्दनः ज्योतिर्मयो ज्योतिर्लिङ्गः आत्मज्योतिर्महानिधिः तापत्रयहरो देवः तापसानां गतिप्रदः त्रिगुणात्मा त्रिकालग्ना त्रिमूर्तिः त्रिदशेश्वरः त्रिलोकात्मा त्रिलोकेशः त्रिविक्रमदयागणः दानशूरो दानशीलः दानधर्मपरायणः दिव्यस्वरूपो दीनबन्धो दीनसन्तापहारकः दीनपालो दीर्घदृष्टि दीर्घवृत्तो दयामयः देवपरात्परो देवः देवज्ञो दैत्यनाशकः द्वारकामायी निलयो धर्मक्षेत्रविहारकः दुःस्वप्नद्विध्वंसको देव दृढव्रतदिग्गन्धिजः दुर्लभो दुर्गमो दार्ढ्य वेदाङ्गसंस्तुतः सर्वधर्मप्रियकरः धर्मेश्वरदयापरः नटराजो नटवरः नाट्यशास्त्रविशारदः नारायणो नराकारः मधुरो मदनाशकः नारसिंहो नादबिन्दुशेषशायी हिरण्मयः नादस्वरूपो नादकरः नानारूपधरो हरः निगमस्तुतसायीशः नित्यशुद्धो वरप्रदः नित्यानन्दो नित्यतृप्तः निराकारो निरञ्जनः नित्योत्सवो नित्यमूर्तिः निरवध्यो बुधप्रियः निराश्रयो नाशरहितः निर्मलो निर्मलात्मकः निर्विकल्पो निराबाधः निर्गुणो निरुपद्रवः निष्प्रपञ्चो निर्विकारः निस्सङ्गो देवपुङ्गवः नीलग्रीवो नीरजाक्षः नानाभाषा विशारदः पंडितो पंडितश्रेष्ठ भवरोगहरो भिषक् परब्रह्मो पशुपतिः पर्तीश्वरमहेश्वरः परमात्मा पराप्रज्ञो परमानन्ददायकः पराशक्तिः परञ्ज्योतिः पापारण्यदावानलः पंचाक्षरो पवित्रात्मा सायिनाथो पुरातनः श्रेयो वः ज्ञानचक्षुः समस्तपरिपालकः पवनो पावनो भोक्ता पुण्या पुण्यफलप्रदः परमानन्दो परातत्त्वः सर्वपापक्षयङ्करः पुराणपुरुषो देवः पञ्चतत्त्वविशारदः प्रकाशो प्रग्रहो सायी प्रत्यक्षो प्रणवाक्षरः प्रदानो प्रेरको सायी प्रीतो प्रीतिवर्धकः प्रशान्तरूपो सर्वज्ञः शान्तिसौख्यप्रदायकः प्रसादो सुप्रसन्नः प्रसन्न परमेश्वरः प्रेमरूपो प्रेमपूर्णः सत्यप्रेमप्रदायकः प्रेमात्मा प्रेम सम्पूज्यः प्रेम बीज जगत्प्रभुः प्रेममूर्तिः प्रेमनिधिः विश्वप्रेम समन्वितः ब्रह्मानन्दो ब्रह्मरूप ब्रह्मज्ञानोपदेशकः ब्रह्मचारी बुधश्रेष्ठः भक्ताभीष्टफलप्रदः बृहद्भावनारूपा ब्रह्मेश हरिरूपवान् भक्तिवश्यो भाववेद्यः भक्तिदो भक्तिवर्धकः भुक्तिमुक्तिप्रदो देवः भक्तिमानसमन्दिरः भक्तजनमन्दारश्च भक्तसायुज्यदायकः भस्मप्रियो भस्मदाता भस्मसृष्टिकरोकरः सुप्रीतो भक्तवरदः महीधरगुणालयः भवतापहरो देवः भवबन्धविदूरकः भव्यो भागवतो देवः भानुमण्डलमध्यगः भूतकृद्भुवनाधारः भार्गवो भीमसुन्दरः भाग्यप्रदो भाग्यबन्धुः भूषणो वासुरेक्षणः
बन्धुरो भुवनः श्रेष्ठः भयकृद्भयनाशकः पीताम्बरोपर्तिवासा लिङ्गमूर्तिप्रदर्शकः पालनेत्रोऽपि नाकदरो कैलासाचलसञ्चार त्रिपुरारी पार्वतीशः गहनोपनिभूषणः दामोदरो दानवारी दुःखदारिद्र्यनाशकः शूलायुधो त्रिलोकेशः त्र्यम्बको त्रिगुणेश्वरः भाग्याब्धिचन्द्रमो देवः भारद्वाजकुलोद्भवः भक्तवत्सलो भक्तिसन्तुष्टः भक्तभाव्यैक्यदायकः बहुरूपो विश्वरूपः विश्वाधारो जगत्पतिः मङ्गलो मङ्गलाकारः मदनो मधुसूदनः मनोहरो महातेजः महासत्वो महामकः महावीर्यो महारूपः वर्णाश्रमविदायकः मन्दस्मितो मधुरभाषिः मनोवाचामगोचरः मन्त्रप्रियो मन्त्ररूपः सर्वमन्त्रविशारदः मन्त्रसारो तन्त्रसारः शतावर्तो महीधरः महनीयो महादेवः महादंष्ट्रो महाक्रमः माता पिता गुरुर्देवः मायातीतमहेश्वरः मोक्षदो मुक्तिरूपेशः मोहमायविनाशकः यज्ञप्रियो यज्ञपतिः यज्ञसंरक्षणोद्भवः यज्ञेश्वरो यज्ञपुरुषः यशस्वी फलदायकः योगिवन्द्यो योगवेत्ता योगक्षेमविचिन्तकः योग्यो योगपतिर्देवः यच्च किन्नरसंस्तुतः रमणीयो साई कृष्णः रागद्वेषविवर्जितः राजीवलोचनो देवः रामो रविकुलोद्भवः रङ्गनाथो साई रङ्गः युगधर्मप्रवर्तकः रागप्रियो रुद्रशक्तिः रुद्रो हरिभयङ्करः लिङ्गेश्वरो लिङ्गरूपः लीलामानुषविग्रहः लिङ्गोद्भवकरो देवः लोकसंरक्षकेश्वरः लोकनाथो लोकबन्धुः लीलानाटकमानुषः लोकपूज्यो विश्वशक्तिः लोकशोकविनाशकः लोकसंस्तुतचारित्रो सदानन्दो सदीक्षणः वरेण्यवरदो साई वन्द्यो वरगुणान्वितः वामनो वामनाकरः वाचस्पतिविचेतनः वरिष्ठो विदेहसञ्चारी सर्वविद्यामनोहरः विघ्नेश्वरो विघ्नहरो विद्याधारो विनायकः विनुतो विनुताकारः विबुधो विबुधप्रियः विबुधाश्रयो वेदस्रष्टः स्वस्तिरो स्वस्तिवर्धकः विशालाक्षो विरूपाक्षः विशिष्टो विनायकरः विश्वम्भरो कपर्दीचः विश्वमङ्गलसिद्धिदः व्यक्तवेदो साई वेदः व्यापको शत्रुमर्दनः विष्णुर्नारायणो साई रामो धर्मधुरन्धरः विद्याधरो वेदपुरुषः वृत्तिसंस्कारदायकः वेदात्मा वेदवेदाङ्गः वेदसारो विधिप्रयः वेदविद्वेदसंसेव्यः वेदशास्त्रगणैस्तुतः शक्तिप्रदो शक्तिधरः शरण्यो शरणप्रियः शरणो शत्रुसंहारिः शत्रुशस्त्रविमर्दनः शाश्वतो शिवशक्तिशः शुभ्रो वैशुद्धशासनः शान्तिदाता नित्यशान्तो शुद्धसुज्ञानबोधकः शून्यमण्डलमध्यस्थो शुद्धाचारप्रियप्रभुः शुभो शुभकरो शेषः शुभाङ्गो शुभमङ्गलः शिष्टसेव्यो शिष्टपालः इष्टदो तुष्टिदायकः शुद्धसत्त्वो शुद्धरूपः शुद्धज्ञाननिधिर्गुरुः शोभनो शुभगो साई श्यामो श्याम
सुन्दरः सञ्जयै सुव्रतः स्वस्थः योगी शरविलोचनः शिरडीशो शिरडिवासः शिष्टजनाश्रयः पर्तिविहारी साई कृष्णा परब्रह्म गुणालयः क्षयवृद्धिविनिर्मुक्तो क्षेत्रपालसमर्चितः श्यामहरो क्षिप्रवरदः क्षेत्रज्ञो क्षामवर्जितः क्षेमदो श्रीकरः साई सकलागमसंस्तुतः सत्यप्रियो सत्पुरुषः सत्यसुन्दरविक्रमः सत्यनारायणो साई विष्णुसद्गतिदायकः सत्यव्रतो सत्यरूपः सत्यधर्मपरायणः सत्यसन्धो सत्यसङ्कल्पः सत्यहायो सतां गुरुः सत्यस्वरूपो सत्यभावो सत्यानन्दप्रदायकः सनातनो साईनाथः सनातनगुणालयः सनातनसारथी देवः सर्वसङ्कल्पसिद्धिदः सकलागमसन्दोहा वन्दितः श्रीपदाम्बुज सत्यवाक्यो राजराजः अन्नदाता उमाप्रियः बदरीकेदारनिलयो साई तिरुपतीश्वरः सर्वमङ्गलकरो देवः दीक्षितो दैत्यनाशकः सर्वाधारो शास्त्ररूपः सर्वशास्त्रविशारदः समर्थो समता दृष्टिः सर्वलोकहितकरः सनकादिमुनिर्वन्द्यो निष्कळङ्को महागुणः समरसो सामरस्यः सर्वविद्यादिभूषणः सर्वसङ्गपरित्यागी साधुसज्जनपोषकः सुन्दरो सान्द्रकरुणः नित्यानन्दो सुदर्शनः सामगानप्रियो देवः सामगानविशारदः सव्यापसव्यमार्गस्था समादानि सदीक्षणः सर्वेश्वरो सर्वदेवः धर्माधारो सतां प्रियः संवर्धको सङ्गरहितो सङ्गी सङ्गवगां प्रियः सिद्धेश्वरो सिद्धिरूपः गुप्तचक्रगदाधरः सोमप्पो सुकृतो सूरिः नीरजाक्षो सुराधिपः सुकुमारो सदाचारी रोचको साधुपोषकः सुप्रसादो स्वप्रकाशः नियमो नित्यपावनः हिरण्यगर्भो नादब्रह्म सर्वदेवमयो गुरुः अविनाशी आश्रमस्था महेशो सर्वपूजितः प्रतिष्ठितामारमणः सगुणो गणपूजितः महीधरो दीनबन्धुः कालभर्ता कृपाकरः त्रेतायुगे रामरूपः द्वापरे यदुनन्दनः कलियुगे सायिरूपः युगकर्ता युगेश्वरः मनुवंशप्रियो देवः मानुषीं तनुमाश्रितः वरावराहो वरदः देवासुरगणाश्रयः सर्वरोगक्षयकरो सर्वदोषविदूरकः ज्ञानस्वरूपो ज्ञानमूर्ति ज्ञानवैराग्यदायकः ज्ञानगम्यौ ज्ञानचक्षो ज्ञानमार्गप्रदर्शकः ज्ञानेश्वरो ज्ञानदेवः ज्ञानविज्ञानबोधकः श्रीशैलवासो लिङ्गरूपः वेङ्कटेशो विचक्षणः क्षीराब्धिनिलयो देवः श्रीनिवासः जगत्प्रभुः प्रतादिपो परब्रह्मः विरजो निर्मदोमरः देवतात्मा देवदेवः नियमाचारपोषकः विश्वदेवो ललाटाक्षः श्रीधरो देवस्तुतः गुहशान्तो निजः सर्गो सर्वशक्तिसमन्वितः देवासुरेश्वरो धन्यः देवासुरगणेश्वरः
व्यासो विस्तरो वाग्मे पक्षो मासः तिथिप्रभुः ऋतुः संवत्सरो हेतुलवमात्रसुविस्तरः सिद्धिद्वारो ज्ञानसारः मोक्षद्वारो त्रिविष्टपः चराचरात्म सर्वात्मः परमात्मा प्रतापवान् पद्मगर्भो ब्रह्मगर्भः महागर्भो गलानिधिः मत्स्यो कूर्मो वटो वृक्षः सुरूपश्च मनोजवः लिङ्गाध्यक्षो सुराध्यक्षः बीजाध्यक्षो दिशाम्पतिः निशाकरो वशकरः दम्भो दमयताम्बरः चक्रधारी लोकचक्रः विश्वभ्रमणकारकः सुमरो समरसन्नाः महाजनो व्रजाधिपः नन्दीश्वरो नन्दसुतो गोपालो गोकुलोद्भवः विचारे लोकसञ्चारी ब्रह्मचारी जनार्दनः निमित्तो नियमो नेता मृदुमार्गो हुतासनः नक्षत्रो विग्रहो बुद्धिः प्रग्रहो त्रिदशेश्वरः व्यालो सुशरणो शून्यः सिकिज्वाले ज्वलाधिपः परीक्षको सहृदयो महोत्साहो महोदयः प्रवीणो निपुणो अभिज्ञः निष्णातो हृष्टमानसः नीलकण्ठो नेत्रदानी सर्वमतसम्मतः पूज्यो पूर्वजो पुण्यः कर्मो कर्मरतः प्रभुः महानुभावो ख्यातवृत्तः लक्ष्मी दुर्गा सरस्वती नानारूपधरो साई शिरडिदेवो ज्योतिर्धरः धर्मस्थलेशो मञ्जुनाथः उडुपीपुरगिरिर्धरः पळनिगिरीशो स्कन्ददेवः रञ्जको रूपदायकः ऊर्ध्वरेतौ ऊर्ध्वलिङ्गः चारुरूपसुलक्षणः अजादैत्यहरो धीरः मारवैरिः गुणाकरः कालयोगी कालमेघः महानादो महाविभुः बहुभूतो बहुधरः दक्षयज्ञविनाशकः पद्मनाभो पद्मपादः विविधाकारशोभितः प्रजापतिः विश्वबाहुः सर्वसाधुनिषेवितः सात्विको सत्त्वसम्पूर्णः श्रीः श्रीलव्रतां प्रियः सर्वसिद्धिप्रदो देवः सर्वपापविनाशकः बलो बलवतां श्रेष्ठः सुमुखो नन्दिवाहनः संग्रहो निग्रहः कर्ता सर्वदः सर्वतोमुखः महावेगो महिमात्मा मनोवाचामगोचरः वज्रबाहो वज्रमूर्तिः वज्रे मूर्तिप्रदर्शनः पितामहः पितृरूपः महालिङ्गो महारुचिः कृपावन्तो कृपानेत्रः कृपापूर्णो कृपेक्षणः प्रसन्नो प्रत्ययो बुद्धिः सर्वो सार्वो शिवो ध्रुवः कलाकारो देवसिंह राजवंशविशोभितः अभिरामो रामलिङ्गः गौरीशोडमरुर्धरः सोलायुधो अग्निनेत्रः चक्री चन्द्रनिभेक्षणः चर्मवस्त्रो भस्मलिप्तो चण्डीशो भुवनोत्तमः अग्रपूज्यो अग्रगण्यः शिशुपालविमर्दनः मुरवैरी अगहरः चकटासुरभञ्जकः शृङ्गी शृङ्गप्रियो देवः सतानन्दो धनञ्जयः नीरजो विरजो वेत्ता वाणी वेणुविशारदः देवासुरनिर्माता देवासुररक्षकः गङ्गाधरो जाह्नवीशः न्यायशीलो सुलोचनः प्राणदो पुण्यरूपश्च प्रणवानन्ददायकः रासप्रियोरुण्डमालः राजराजेश्वरो शिवः सदानन्दो नादबिन्दुः वस्यो बहुगुणाश्रयः अनिरुद्धो रुद्ररूपः रूढो रूढव्रतां प्रियः रूपः वेदसंरूपः यानो याननियन्त्रकः यशस्वी सफलः साधुमोचको
साधुवर्धनः मेझो मेदको मेधामृष्टो मृष्टिवतां प्रियः मृडो मृगधरो चिन्त्यः मृडानीपतिरिष्टदः मूलमूर्ति मूलकर्ता मूलसंवर्धनप्रियः करिराजेन्द्रवरदो शौरी शूरजनाश्रयः परिष्करणो परिष्कर्तः परिवादनतत्परः परिसंख्या परिकरः चक्रपाणिः युगाश्रयः विश्वमङ्गलरूपेशः विश्वमङ्गलकारकः सुरोत्तमो हृषीकेशः ज्ञाननिधिप्रदायकः चित्रावतीतैरवासो पर्तिब्रह्मा सदाशिवः सुरोत्तमो हृषीकेशः ज्ञानसिद्धिप्रदायकः चित्रावतीतीरवासो पर्तिब्रह्मा सदाशिवः सिद्धार्थो सङ्कटहरः सत्यं तु शिवसुन्दरः शाश्वतो शान्तिदाता च शुभाङ्गो धैर्यवर्धकः शुद्धसत्त्वस्थितो देवः शुभवस्त्रो शुभङ्करः श्रुतिस्मृतिसम्पन्ना च अभेदशिरडीश्वरः अर्धनारीश्वरो देवः अनन्तनुतकीर्तनः अनाथनाथो साईशः कनकाम्बरशोभितः सुदर्शनो विधाता च अव्ययो दिग्गन्धिजः न्यायनेत्रो गुरुतमः सुतपोपापर्जितः अप्रमत्तो प्रतिष्ठाता समयज्ञो परिग्रहः महाकोशो स्वस्तिदाता वत्सलो भूरि दक्षिणः विनयो विरामो वीरो विरामो प्रणवाक्षरः शुभाङ्गो कुमुदो गोपः ज्योतिर्गणसुपूजितः पूर्णो गण्यो प्रशान्तश्च प्रकाशात्मा प्रतिष्ठितः वन्द्यो वस्यो सांसाक्षः मेघश्यामो मनुप्रियः धनमाङ्गल्यदाता च धर्मस्थापनतत्परः लावण्यलक्ष्मीरूपा च वसुप्रदविचक्षणः जगद्रक्षः जगत्साक्षी जगत्स्रष्टा जगत्पतिः जगत्सेव्यो जगन्नाथः वरशीलजनोत्सवः विश्रुतात्मा जितामित्रः महातेजोधराधरः जङ्गमो जगतां कीर्तिः सर्वधर्मसमन्वितः भुवनो परमात्मा च मुक्तानां परमागतिः एवं नाम सहस्राणि सत्यसायी प्रकीर्तितम् ॐ तत्सदिति श्रीभगवान् सत्यसाई सहस्रनामस्तोत्रं सम्पूर्णं श्री साई रामकृष्णार्पणमस्तु।